शन्ताकारं भुजन पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि धृध्यान गम्यम् वन्दे विष्टुं भव भयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकंशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय दाक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय रूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीट कुण्डलं सपीत वस्त्रम् सरसि सहार वक्ष शोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीनम